अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीदेवता महालक्ष्मीप्रीत्यर्थे जपे विनियोगः इन्द्रभुवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यम् सत्यं त्वं ब्रूहि गिष्पदे श्रीगुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितम् ब्रह्मोवाच शिरोमी विष्णुपत्नी च ललाटमृत्योद्भवा चक्षुषी सुविशालाक्षी श्रवणी सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा रूपिणी मुखं पातु महालक्ष्मी कण्ठं वैकुण्ठवासिनी स्कन्दो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुद्वैद्रविणी पातु करौ हरिवराङ्गना वक्षपातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षीं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ नमस्कृता नखं तेजस्विनी पातु सर्वाङ्गं करुणामयी लोकरक्षार्थं निर्मितं कवचं श्रिया ये पङ्क्तिमहात्मानते धन्या जगत्रयी कवचेनावृताङ्गानां जनानां जयता सदा मातेव सर्वसुखदा वे अमरेश्वरी भूयसिद्धिमवाप्नोति निर्दिष्टं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं ह्यः पटेश्च धर्मात्मा सर्वान् कामानवाप्नुयात् श्रीगणेशाय नमः अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीदेवता महालक्ष्मीप्रीत्यर्थे जपे विनियोगः इन्द्रभुवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गिष्पदे श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितम् ब्रह्मोवाच शिरोमी विष्णुपत्नी च ललाटमृत्योद्भवा चक्षुषी सुविशालाक्षी श्रवणी सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कण्ठं वैकुण्ठवासिनी स्कन्दो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुद्वै पातु करौ हरिवराङ्गना पक्षपातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षीं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ नमस्कृता नखं तेजस्विनी पातु सर्वाङ्गं करुणामयी लोकरक्षार्थं निर्मितं कवचं श्रिया ये पन्तिमहात्मान ते च धन्या जगत्रयी कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा वे त्वम् अमरीश्वरी भूयसिद्धिमवाप्नोति निर्दिष्टं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं ह्यः पटेश्च धर्मात्मा सर्वान् कामानवाप्नुयात् श्रीगणेशाय नमः अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीदेवता महालक्ष्मीप्रीत्यर्थे जपे विनियोगः इन्द्रभुवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गिष्पदे श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितम् ब्रह्मोवाच शिरोमी विष्णुपत्नी च ललाटमृत्योद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कण्ठं वैकुण्ठवासिनी स्कन्दो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुद्वै पातु करौ हरिवराङ्गना वक्षपातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षीं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ नमस्कृता नखं तेजस्विनी पातु सर्वाङ्गं करुणामयी लोकरक्षार्थं निर्मितं कवचं श्रिया ये पन्तिमहात्मान ते च धन्या जगत्त्रयी कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा वे त्वम् अमरेश्वरी भूयसिद्धिमवाप्नोति निर्दिष्टं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं ह्यः पटेश्च धर्मात्मा सर्वान् कामानवाप्नुयात् श्री श्रीगणेशाय नमः अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीदेवता महालक्ष्मीप्रीत्यर्थे जपे विनियोगः इन्द्रभुवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि श्रीगुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं ब्रह्मोवाचा शिरोमी विष्णुपत्नी च ललाटमृत्योद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कण्ठं वैकुण्ठवासिनी स्कन्दो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुद्वै पातु करौ हरिवराङ्गना वक्षपातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षीं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ नमस्कृता नखं तेजस्विनी पातु सर्वाङ्गं करुणामयी लोकरक्षार्थं निर्मितं कवचं श्रिया ये पन्तिमहात्मानते च धन्या जगत्रयी कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा वेत्वं अमरेश्वरी भूयसिद्धिमवाप्नोति निर्दिष्टं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं ह्यः पटेश्च धर्मात्मा सर्वान् कामानवाप्नुयात् श्रीगणेशाय नमः अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीदेवता महालक्ष्मीप्रीत्यर्थे जपे विनियोगः इन्द्रभुवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गिष्पदे श्रीगुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितम् ब्रह्मोवाच शिरोमी विष्णुपत्नी च ललाटमृत्योद्भवा चक्षुषी सुविशालाक्षी श्रवणी सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कण्ठं वैकुण्ठवासिनी स्कन्दो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुद्वै पातु करौ हरिवराङ्गना वक्ष च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षीं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ नमस्कृता नखं तेजस्विनी पातु सर्वाङ्गं करुणामयी लोकरक्षार्थं निर्मितं कवचं श्रिया ये पन्तिमहात्मानते धन्या जगत्रयी कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा वेत्वं अमरेश्वरी भूयसिद्धिमवाप्नोति निर्दिष्टं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं ह्यः पटेश्च धर्मात्मा सर्वान् कामानवाप्नुयात् श्रीगणेशाय नमः अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीदेवता महालक्ष्मीप्रीत्यर्थे जपे विनियोगः इन्द्रभुवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि श्रीगुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं ब्रह्मोवाच शिरोमी विष्णुपत्नी च ललाटमृत्योद्भवा चक्षुषी सुविशालाक्षी श्रवणी सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मी कण्ठं वैकुण्ठवासिनी स्कन्दो मे जानकी पातु भुजो भार्गवनन्दिनी बाहुद्वै पातु करौ हरिवराङ्गना पक्षपातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षीं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ नमस्कृता नखं तेजस्विनी पातु सर्वाङ्गं करुणामयी लोकरक्षार्थं निर्मितं कवचं श्रिया ये पन्तिमहात्मान ते च धन्या जगत्रयी कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा वे त्वम् अमरेश्वरी भूयसिद्धिमवाप्नोति निर्दिष्टं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं ह्यः पटेश्च धर्मात्मा सर्वान् कामानवाप्नुयात्